चंद्रम च दशमं तु विनायकं एकादशं गणपतिं द्वादशं तु गजानन द्वादशैतानि नामानि त्रिसन्दं वपडे नरः अच विघ्नभयं तस्य सर्वसिद्धिकरप्रभ विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं षड्भिर्मासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादः। Yeah.
ಪ್ರಥಮ
ప్రణమ్య శిరసా దేవం గౌరీ పుత్రం వినాయకం
Lambodara Panama, the
प्रसाद वाटून द्या आधी त्याला.